शुक्लं ब्रह्म विचार सार परमा मध्यं जगत व्यापिनी वीणा पुस्तक धारिणी भेदं जड्यान्धकारपहं हस्ते स्फटिकमालिकां विदधति पद्मासने संस्थितं वंदे तां परमेश्वरीं भगवतीं बुद्धिप्रदा शारदं ओं बुद्धि प्रदा शारदं। शुभ अपराह्नं सर्वेषां कृते मम हार्दिक प्रणाम। वरेण्याः अस्माकं कुलपुरोधाः अध्यक्ष महोदयाः अत्र उपस्थिताः विद्यालयस्य संयोजिका सर्वे पर्यवेक्षकाः पर्यवेक्षिकाः च तथैव अत्र उपस्थिताः सर्वे गुरुचरणाः पुनः अहं स्वागतं करोमि ये छात्राः अत्र उपस्थिताः सन्ति ऑनलाइन मध्ये तेषां कृते सर्वेषां कृते मम हार्दिक शुभकामना विज्ञाय अद्यतन कार्यक्रमं प्रारम्भं कर्तुं गच्छामि। प्रथमतः यत् किमपि कुर्मः तर्हि भगवतः आशीषम् एकान्त आवश्यकम्। भगवत आशीषं विना किमपि कार्यम् अपि न भवति। अतः उच्यते आशीर्वचन संयुक्त स्तुति जस्मात् प्रयुज्यते देव द्विज नृपादीनां तस्मात् नाम्दीति संगीता इति हेतुः कारणातः अहं श्री जगन्नाथ से चरण कमलयो प्रणाम पुरस्सरः अद्य तेजस्विनी साहुम् अहम् आह्वयामि। सा मंगलाचरणं कृत्वा अद्यतन कार्यक्रमस्य प्रारम्भं करिष्यति। तेजस्विनी। कदाचित् काळिन्दी तटविपिन संगीत करबो मुदाभिरे नारी बदन कमला स्वाद मधुपः रमा शम्भुर्ब्रह्मा मरपति गणेशार्चित पदो जगन्नाथ स्वामी नयन पथगामी भवतु मे जगन्नाथ स्वामी नयन पथगामी भवतु मे भुजे सावे वेणु शिरसि शिखि पूजं कटितटे दृक्कूलं नेत्रान्ते सहचर कटाक्षं विदधते सदा श्रीमद्वृन्दावन वसति लीला परिचयो जगन्नाथ स्वामी नयन पथगामी भवतु मे जगन्नाथ स्वामी नयन पथगामी भवतु मे भवतु मे भवतु मे। धन्यवादः। साधुवादः। भवतीनां कृते बहु सुंदर रूपेण जगन्नाथ अष्टकस्य पदद्वयं सम्यक रूपेण गीतवती अधुना अस्माकं कार्यक्रमः प्रारम्भं जातम्। तर्हि प्रश्नम् एकम् अस्ति, किमर्थं कार्यक्रमः, तस्य कारणं किं, तद्विषये उच्यते प्रयोजनं न मन्दोऽपि प्रवर्तते, प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। यद्यपि किमपि कारणं नास्ति एक मूर्खः अपि किमपि कर्तुं न अर्हति। अतः उच्यते अस्य सभायाः किमपि कारणं स्यात् तद् कारणं सभाया अभिमुखम् अत्र प्रदानं कर्तुं अहम् अस्माकं संस्कृत छात्रीं अनुष्का पण्डाम् आह्वयामि। अनुष्का, अधुना
भवति सभाया आभिमुख्यं प्रेषणं कुर्वन्तु। सम्माननीयाः अध्यक्षपादाः, अत्र उपस्थिताः गुरुचरणाः, तथैव मम मित्राणि, अहम् अनुष्का पण्डा, नवमी कक्षायाः छात्री भवतां पुरतः स्थित्वा सभायाः आभिमुख्यविषये किञ्चित् वक्तुं कामोऽस्मि। श्रावणमासस्य पूर्णिमातिथौ संस्कृतदिवसः परिपाल्यते। अस्माकं विद्यालये तस्मात् दिनात् अद्य यावत् संस्कृतसप्ताहः आयोज्यते। तत्र भाषण, श्लोकावृत्ति, पाठचक्र, प्रश्नोत्तरी प्रतियोगिता आयोजितः। सर्वे छात्राः संस्कृतभाषा वार्तारूपं कृत्वा कार्याणि कृतवन्तः। अद्य भवति समारोपदिवसः। संस्कृतसप्ताहस्य समारोपदिवसं पालनं कर्तुं वर्ये सर्वे प्रस्तुताः। इतोपि विशेषं किमपि न वदामि इति उक्त्वा विरमामि। जयतु भारतं, जयतु संस्कृतम्। सत्यम्, अतीव शोभनम्। अस्माकं विद्यालये संस्कृत सप्ताह कार्यं चलन् आसीत्। अद्य तु तस्य वर्तते समापन उत्सवः। तदर्थं वयं सर्वे कार्यरताः अस्मिन् प्रसङ्गे। अस्तु, यत् भवतु। उच्यते, एकं श्लोकं मनसि आगच्छति, तत्तु वर्तते साहित्य संगीत कला विहीन साक्षात् पशुपुच्छ विषाणहीन तृणन्न खादनमपि जीवमान तद्भागधेयं परम पशूनां। सर्वे सन्ति, पशवः सन्ति, पुनः मनुष्याः सन्ति। यद्यपि मनुष्याणां पार्श्वे साहित्य संगीत किमपि नास्ति, सः पशु सदृश समानः वर्तते। तदर्थं मानव कला प्रियः वर्तते, मानव संगीत प्रियः वर्तते। अर्थात संगीत नास्ति चेत् अस्माकं जीवनं न भवति, तत् जडवत् वर्तते। तदर्थम् अद्यतन सभायां संगीत माध्यमेन सुरस सुबोधा विश्व मनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना इति संगीत माध्यमेन वयं सर्वेषां कृते स्वागतं कुर्मः। अहम् अधुना अस्माकं संगीत पक्षतः ये शिक्षकाः सन्ति, अहम् अनुरुध्ये ते अत्र संगीतगानं करिष्यन्ति इति। सुरस सुबोधा विश्व मनोज्ञा ललिता हृदया रमणीया ललिता हृदया रमणीया। सुबोधा विश्व मनोज्ञा ललिता हृदया रमणीया सुरस सुबोधा विश्व मनोज्ञा ललिता हृदया रमणीया। अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। सुरस सुबोध विश्व मनोज्ञा। कवि कोकिल वाल्मीकि विरचित रामायण रमणीय कथा कवि कोकिल वाल्मीकि विरचित रामायण रमणीय कथा। अतीव सरला मधुर मंजूल अतीव सरला मधुर मंजूल नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। सुरस सुबोध विश्व मनोज्ञा।
व्यास विरचिता गणेश लिखिता महाभारते पुण्यगाथा व्यास विरचिता गणेश लिखिता महाभारते पुण्यगाथा कौरव पांडव संग्राम थीरा कौरव पांडव संग्राम थीरा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना सरस सुबोध विश्वमनोज्ञा ललित हृदय रमणीया सरस सुबोध विश्वमनोज्ञा ललित हृदय रमणीया अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। भूयो भूयो धन्यवाद तेषां कृते जे संगीतं परिवेशनं कृतवन्तः बहु शोभनं प्रकृतया सरस सुबोधा विश्वमनोज्ञा ललिता हृदया रमणीया यद्यपि कोऽपि प्रश्नं पृच्छति संस्कृत कीदृशी वर्तते तर्हि संस्कृतं वर्तते सरस सुबुद्ध्य यत्किमपि भवति चेत् तर्हि बोधगम्यः भवति तत्तु वर्तते संस्कृतम्। वयं सर्वे छात्राणां कृते प्रश्नं कृतवन्तः भवान् किमर्थं संस्कृतं नीतवान् कोऽपि वदति अहं संस्कृतं नीतवान् केवलम् अङ्कनिमित्तम् अधिक अङ्कं प्राप्स्यामि तदर्थं संस्कृतं नीतवान्। अन्य कोऽपि वदति अहं संस्कृतं नीतवान् केवलं ब्राह्मण परिवार तदर्थं संस्कृतं नीतवान्। अन्य कोऽपि वदति संस्कृते विशेष लेखनं नास्ति तदर्थमपि संस्कृतं नीतवान्। अन्य केचन वदति नहीं मम पितामाता ते वदन्ति भवान् संस्कृतं नयतु कारण अधिक अंकम अहं न जानामि संस्कृतं परन्तु पितामाता वदन्ति संस्कृतं नयतु तदर्थं संस्कृतं नीतवान्। एवं प्रकारेण बहवः छात्राणां विविध प्रकारेण मतव्यक्तं कुर्वन्ति। अतः संस्कृत नयन्ति तदनन्तरं तेषां अनुभव किमर्थं वर्तते ते किं चिन्तयति संस्कृतं नीत्वा अन्ते किं भवति कारणं पुनः दिन व्यापी संस्कृत कार्यक्रम अभवत् छात्रा संस्कृतं नीतवन्तः तर्हि वयं तेषां मुखात् एकवारं शृणुमः संस्कृतं नीत्वा तेषां अनुभव किमर्थं कथम् अस्ति इति। अतः अधुना तद् अनुभवं कथयितुम् अहम् एक छात्रम् आह्वयामि सः तु वर्तते अष्टमी कक्षायाः छात्रः सोहम महान्ति। बहवः छात्राः वदन्ति चेत् तथापि एक छात्राणां कृते अवसरः दीयते कारण समय तु स्वल्पः वर्तते तदर्थं सोहम महान्ति अहम् आह्वयामि सः एकः एव वदिष्यति संस्कृतस्य अनुभवं किम्। शुभ अपराह्नः नमः सर्वेभ्यो अहं सोहम महान्ति अष्टमी कक्षायां छात्रः मम अनुभवं वक्तुम् इच्छामि। प्रथमतः मम भयमासीत् संस्कृतं पठितुं परन्तु मम मातापित्रोः उपदेशेन संस्कृतं नीतवान्। पुनः यदा कथायां मम संस्कृतशिक्षकः पाठितवान् तदा मम आग्रहं जातं। तत्र श्लोकः गीतं श्रुत्वा मम आनन्दः अभवत्। पुनः संस्कृतसप्ताहे अहं श्लोकस्पर्धा प्रश्नोत्तरी मध्ये भागं नीतवान्। अधुना मम आग्रहं जायते अतः अहं विद्यालयस्य अध्यक्षं संयोजिका पर्यवेक्षिका तथैव संस्कृतशिक्षकस्य कृते कार्तिज्ञं समर्पयामि। धन्यवादः। भवतां दिनं मङ्गलं भवतु। अस्तु अतीव सुन्दरं स्वल्प वाक्येन सः तस्य अनुभवम् उक्तवान्। अधुना वयं पश्यामः किं केवलम् एवं भाषणं भवति न संस्कृत विभाग मध्ये किमपि कार्यं भवति तद् सर्वम् एक सप्ताहं व्यापी किं किम् अभवत् एक तत्र वर्तते चित्र प्रदर्शनी एकवारं पश्यामः। अहं दीप्ति गुरवम् अनुरोधं करोमि सः तत्र करिष्यति चित्र प्रदर्शनम् इति।
भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो know नः that student प्रचोदयात्। also the day of Sanskrit week. As we are observing Sanskrit week, language has some significance, and language is the medium of communication. Language is not only the medium of communication, we are also using symbols and signs as a medium of communication. And the ancient Indians, they consider Sanskrit as their bhasha because they thought that this is the language of God. And the script is known as Devanagari or Devanagari, means which is used in the cities of gods. So it is an ancient language, and it is also village is there in India. The village name is Mathur or Mathur, M-A-T-T-U-R or M-A-T-H-U-R of Karnataka. So use different languages for better communication. I hope you will use different languages for your betterment and better. Thank you. Thank you. भूर्भुवस्वः तत्सवितुर्वरेण्यं के भावो न भावो विद्यते सतः उभयोरपि दृष्टान्तस्त्वनयोस्तविदर्शिभिः अविनाशी तु तद्विद्धि येन सर्व इदं ततं विनाशमव्ययस्यास्य भूर्भुवस्वः तत्सवितुर्वरेण्यं के भावो न भावो विद्यते सतः उभयोरपि दृष्टान्तस्त्वनयोस्तविदर्शिभिः अविनाशी तु तद्विद्धि येन सर्व इदं ततं विनाशमव्ययस्यास्य के भावो न भावो विद्यते सतः मे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते शूद्रं हृदय दौर्बल्यं मे समुपस्थितम्
you, Tanvi Tapaswini, for this beautiful thought. Now it's time to learn something from our learned colleague, and he is none other than Dr. Devendra Pati sir. Sir, please come and please do enlighten us with your beautiful words. And he wants to highlight something about the importance of Sanskrit week. Sir, please come and say something. धन्यवाद महाशया। वरेण्य अध्यक्ष महोदय, सम्माननीय तत्वावधारक मंडली, अंतरंग सहकर्मी वृंद एवं प्राण प्रतिम छात्र छात्रीगण, संस्कृत सप्ताह पालन अवसर रे समस्त को हार्दिक शुभेच्छा एवं अभिनंदन ज्ञापन करिबार गौरव अर्जन करुछि। मते ई अवसर रे किछि वक्तव्य देवार सुजोग प्रदान करिथिबारु संपृक्त अधिकारी माननकु एवं परिचालक माननकु कृतज्ञता ज्ञापन करुछि। पिला दिने गोपीनाथ महांतींकर एक पक्का और सुश्रुतंक उपाख्यान पढ़िली, से कथार तात्पर्य और प्रासंगिकता मर्मे मर्मे अनुभव करी। गुरुदेव चरक अभिनव उपाय सुश्रुतंकर परीक्षा नौ। आजिकल जमिति पीरियडिक असेसमेंट होउची, बा टिके पूर्वरु तेला फॉर्मेटिव असेसमेंट, समेटिव असेसमेंट, सेही शैली रे गुरु परीक्षा नौ। सुश्रुत स्नान करने को जाइछंती, नदी स्नान सारी फेरिया बाटरे देखिले गछ डाल बसी पक्षीटे कहूची, राबुची, काकली करुची, कोरुक कोरुक कोरुक। सुश्रुत तार उत्तर दौरान जे ठीक समय खाए, अल्प खाए एवं सुषम खाद्य खाए। परिप्रकाशर माध्यम था संस्कृत। संस्कृत भाषा पांडित्य अर्जन करथिबा व्यक्ति माने राज दरबार उच्चासन लाभ करू। जेतले महाकवि कालिदास को तांकर जने समस्पर्धी पचारिचंती, आपन पाखरे कोन संपत्ति अछि? बोले जने धनहीन कवि पाखरे आ किछि नाही, मात्र केतखंडी काव्य मेघदूतम, कुमार संभवम, अभिज्ञान शाकुंतलम, मालविका। केते राजा महाराजा आछंती जाइछंती, किंतु ये सब चिरकाल अमूल्य संपद ही आम अपनी भंडारे रही। सुधीवृंद, आमे जदि से सब को भूली जिबा ताले विश्व साहित्य प्रति एवं मां सरस्वती प्रति अक्षुण्ण। आमे जो तत्सम शब्द व्यवहार करू ता मुख्यतः संस्कृत भित्तिक शब्द। आमे कृदंत प्रत्यय रे धातु निष्पन्न शब्द रे जहाँ व्यवहार करू तार मूल उत्स मध्य संस्कृत। तेणु आमे पितामही पाखरे ऋणी रहिला परी, जजमा पाखरे ऋणी रहिला परी आमे सब बेले ता पाखरे ऋणी हेकि रही। अनेक समय आमे संस्कृत बुझी पारुना, किंतु तार स्पंदन आम प्राणतंत्री को अस्थि मज्जा को स्पर्श करिଥାଏ। जेमिति कहा जाइछि, बुझ न बुझ पढ़ गीता, रुचु न रुचु बुझ पिता। न बुझी पारले भी गीता पढ़ी देले तू उपकार पाई, तते स्वादिष्ट न हेले भी पिता खाई देले तू तार उपकार पाई। अखंड विश्वास, अप्रतिहत विश्वास देवता माने बोधे संस्कृत भाषा रे बुझंती, संस्कृत भाषा रे कथा ने को भाषा रे आपण पुरी मंत्र उच्चारण पाई स्वभावतंतु को आमे विस्मरी जीवा। एवं ईश्वर कोनसी गोटे भाषा रे आसी यदि केबे लिपिबद्ध करिसंती एवं अति ग्रहणीय सर्वजन द्रुत किंवदंती कहूची, से भाषा होती गुरुत्व सम प्राधान्य प्रदान करा। आम किसी कम उल्लासर प्रसंग, सबु भाषा को आम भल पाइबा, सम्मान दबा। धन्यवाद। And they start reading some. Thank you. परिणिका दशमी कक्षायाः छात्रा अधुना संस्कृत महत्वम् इति विषये कञ्चित् शब्दं वक्तुम् इच्छामि। संस्कृतं जगतः अति प्राचीना समृद्ध शास्त्रीय च भाषा वर्तते। संस्कृतं भारतस्य जगतः च भाषासु प्राचीनतमा। भारतीय भाषासु बहुमूल्य संस्कृत शब्दः उपयुक्तः। भगवद्गीता, पुराणानि, समृद्धग्रन्थः च सर्वसाहित्यं संस्कृतस्य महत्त्वं दर्शयति। प्राचीन समये परिणिका महत्वं विषय
किञ्चित् वक्तुम् इच्छामि। संस्कृतभाषाभाषाणां जानानि भवन्ति सर्वेषु भाषासु ऐसा भाषा दिव्यगृहिण वाणी भाषा भवन्ति। ऐसा भाषायाः महत्त्वं न केवलं भारतवर्षे अस्य भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो Amitesh, now I am going to request Dr. Sarbadaman Singh to express his view on Sanskrit Divas. Sir, please. Thank you, Dipanjali madam. A very good morning to all of you, respected Pramod sir, supervisor, my dear colleague, teachers and students, those who are present both in offline and online mode. Especially Sanskrit and science. How are they interrelated? How Sanskrit literature enriched science? See, Kannada has given the vivid description about atomic theory. Now, plane accident at the time of landing and takeoff can take place. My dear friends, breathing, anesthesia. Now we are taking medicine, then anesthesia doctor giving medicine. But that time Indian scientists, they developed the Mohovidya, hypnotism, and they did the surgery. So all these things are mentioned in Sanskrit literature in India. To do research, you can get lots of clue, lots of source, lots of data, lots of information from Sanskrit literature. Sanskrit literature till it has its importance. Till now, one Sanskrit newspaper is publishing, that is Sudharma. If you go to Karnataka in Mettur district, that's a common language. Sanskrit is a common language of all the villagers. Thank you, everybody. Thank you. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। यत् भवतु यथा कथञ्चित् अस्माकं संस्कृत विभागस्य एवं प्रतिदिनं कार्यक्रमः जातः। तत् प्रथमदिने अस्माकम् उद्घाटनं जातं। तत्तु किमर्थं यान्त्रिको दोषो इति प्रथमदिनस्य तत्र नाभवत् इति मन्ये। अधुना पुनः वयम् अस्माकम् अन्य कार्यं वर्तते। चित्र प्रदर्शनी अनन्तरम् अस्माकम् अस्ति एकं नृत्यं। छात्राः संस्कृत गीतेन नृत्यं कृतवन्तः। तत्तु वर्तते देवव्रत शिक्षकेन अत्र प्रतिपादितं जातं नृत्यम्। अनुरुद्धे सह नृत्यम् अपि उन्मोचयतु।
देशो भारतं मम भाषा संस्कृतं मम देशो भारतं मम भाषा संस्कृतं जन्मभूमिरस्माकं भारतं भारतम् जन्मभूमिरस्माकं भारतं भारतं जननी वाङ्मयस्य संस्कृतं संस्कृतम् अनाद्यनन्द विश्वविदित शौर्य धैर्य कीर्ति कलित भारतीया वयं भारतीया वयं भारतीया वयम् अनाद्यनन्द विश्वविदित शौर्य धैर्य कीर्ति कलित भारतीया वयं भारतीया वयं भारतीया वयम् पुण्यभूमिरस्माकं भारतं भारतम् पुण्यभूमिरस्माकं भारतं भारतं धरणीन सर्वधर्म संस्कृता संस्कृता हिन्दू क्रिस्त सिख मुस्लिम जाति मत विभाग रहित भारतीया वयं भारतीया वयं भारतीया वयम् हिन्दू क्रिस्त सिख मुस्लिम जाति मत विभाग रहित भारतीया वयं भारतीया वयं भारतीया वयम् वेदभूमिरस्माकं भारतं भारतम् वेदभूमिरस्माकं भारतं भारतं सर्वजनसमैक्य भावबन्धुरं भारतं सत्यधर्म स्नेह शान्ति विश्वबन्धु भावभरित भारतीया वयं भारतीया वयं भारतीया वयम् धर्म स्नेह शान्ति विश्वबन्धु भाव भरित भारतीया वयं भारतीया वयं भारतीया वयम् भारतीया वयं भारतीया वयं भारतीया वयम् अतीव शुभनम बहु सुंदर रूपेण अत्र नृत्यम अभवत अतः धन्यवादं गच्छति देवव्रत गुरुणां कृते बहु सम्यक् रूपेण प्रतिपादितवन्तः। अधुना समय आगत अस्माकं संस्कृत दिवसे किं किम् अभवत तत्तु एकस्मिन् पुटके वयं तत्र संग्रहं कृत्वा रक्षितवन्तः। तत्तु उच्यते संस्कृत सप्ताह मंजरी इति पत्रिका। अतः संस्कृत सप्ताह मंजरी पत्रिकाम् उन्मोचयितुम् अहम् अध्यक्ष पादैः अनुरोधं करोमि, परन्तु अध्यक्षाणां पक्षतः अधुना अहम् अस्माकं संयोजिका श्रीमत्याः इंदिरा भट्टाचार्य महोदयैः अनुरोधं करोमि, सा अत्र आगत्य अत्र अस्माकं संस्कृत मंजरी पत्रिका उन्मोचनं करिष्यन्ति। तैः सह पुनः अस्माकं पर्यवेक्षिकाः कृते अनुरोधं करोमि सर्वे अत्र आगत्य अस्माकं संस्कृत पत्रिका उन्मोचनं करिष्यन्ति। निहर्ष
अस्तु, बहु सम्यक् रूपेण अत्र अभवत्। अधुना अहम् अस्माकं संयोजिकाम् अत्र किञ्चित् आशीर्वचनं छात्राणां कृते दातुम् अहम् अनुरोधं करोमि। Very good afternoon to one and all present, online and offline, on the valedictory function of Sanskrit Week. Revered Principal Sir, Dr. K.C. Satpathy, my dear colleagues and my dear students of this esteemed institution for which we arrange all the programs throughout the year. Dear students, we all know that Sanskrit is the mother, means the origin of all languages. From it, all Indian languages originated. Sanskrit is our culture, our heritage, our identity. All of our ancient Indian literature are written in Sanskrit. And as it is not the common language for the people to use, we are ignorant about it. And all this wealth are locked in the pages of those books. Students, you know that Sanskrit is our language. I don't know how many students they do their higher studies in Sanskrit or they do research on it. I don't have the data with me, but I know that foreign countries like China, Germany, Russia, and others, they and many more other countries, the students, they have that interest for our literature, and the scholars, they do research on Sanskrit and they want to know about the Indian culture. So, students, the yogas, the slokas, all these things, now after research we have found they have a magical effect on our body, on our mind, and on our soul. Beside the physical, the wealth for what we are living, we are striving, beside that something else is there. That is the peace of the mind. And we can derive these things, this peace of mind, body, and soul from our literature. And that is there, the ancient literature I'm referring, that is from the books that is written in Sanskrit. So students, now it is your duty. Many of you have opted for Sanskrit as your subject, probably to score marks. That is also important. We cannot ignore it. But by that way, reading something, if you find interest, it may be that we are exploring the things in front of you. And some of you slowly will love the language. And you may think that in my future life, I'll do study with this. I want to explore it. And it may be my profession. It may be. We are there to give you the opportunity, the platform, so that you can explore. I don't want to elongate my speech. You all have participated so well, enthusiastically in all the competitions. Thanks to our Sanskrit sir. He has arranged all the things. Our other teachers also help them, and you students, though you are not physically present with us, but virtually you are there connected always with us. Your parents also supported. I'm thankful to them, and we are able to celebrate or observe
this Sanskrit. Lastly, I want to conclude my this what I am saying today in front of you by a famous quote. You all know it. उद्यमेन हि सिद्धन्ति कार्याणि न मनरथै नहि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगा. This is a very famous quote or sloka or whatever it is in Sanskrit. I have also read Sanskrit in my school days up to class 10. Little bit I can read and understand. So here if I translate it, you all know, I know it. But still, that if we only desire or wish that I should achieve it, I should get it, then our desire will not be fulfilled. We can dream, we can desire, but we will get only that what we deserve. That means that deserve, how it will come? Because how it will come? You have to achieve that your goal. You have to work hard. You have to plan. Then you have to work upon it. And ultimately, definitely, you will be able to reach your goal. What you have dreamt or what you have desired. If I translate the Sanskrit sloka, that the first line probably I have made it clear. The second line, that is, if a lion, the king of jungle, mighty, powerful, but on its own, if he is asleep, that time automatically its prey, deer or other animals, automatically would not come and surrender to them, to the lion, that please eat me or fulfill your hunger. To an animal, to fulfill its hunger, it has to also work hard. It has to run after its prey, then only it will get it. So like that, you have that talent, you have that potential, you dream, you desire, but if you don't work on it, if you don't try for it, then you cannot achieve it. So let us all conclude by this saying that yes, all the languages, not only Sanskrit, this is the, what I'll say, that is the communication tool. We can reach to the people. I may have knowledge, but it will not go to others if I cannot communicate it. So all the languages, due respect, but as Sanskrit is the mother of all language, my greatest tribute or what I'll say, my all respect to that language. So Jayatu Sanskritam, I can say, and Jai Hind. Thank you, Vande Mataram. Thank you all. अस्तु, धन्यवाद. अहम भवतां कृते कार्तज्ञं विनिदोयामि. भवती अति सुंदर रूपेण संस्कृतस्य महत्वम् उपरि प्रतिपादितवती. उच्यते उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः. तत्र अस्माकं संयोजिकया अत्रैव उद्बोधितवती अति सम्यक् रूपेण. पुनः वदति अपि संस्कृतं वर्तते सर्वासां भाषाणां जननी. यद्यपि संस्कृतं भवति सर्वासां भाषाणां जननी, तर्हि भाषाणां जननी इत्युक्ते अधुना तत्तु मातामही सदृशः वर्तते सा भाषा. अस्तु, तदर्थम् अस्माकं संस्कृत विभाग पक्षतः तथैव चन्द्रशेखरपुर विद्यालय पक्षतः हार्दं कार्तज्ञं वितनोमि. अधुना समयः आगतः. किं कुर्मः इत्युक्ते येषां कृते सर्वे छात्राः श्रोतुम् उत्साहमाणाः सन्ति, ते तु परीक्षा तु दत्तवन्तः, परन्तु यः परीक्षा ददाति तस्य फलाफल यदा आगच्छति सर्वे उत्साहिन वर्तन्ते. मम फल कीदृशं भविष्यति, अहं तत्र किम् उत्तीर्ण भवामि वा न. तथैव अत्र संस्कृत सप्ताहे बहूनि
कार्यक्रमाणि जातानि तत्र संस्कृत भाषण प्रतियोगिता, पुनः संस्कृत श्लोक प्रतियोगिता, पुनः संस्कृत रस प्रश्न इत्युक्ते प्रश्नोत्तरी प्रतियोगिता, बहुविधः प्रतियोगिताः जाताः। सर्वे छात्राः उत्साहिनः सन्ति ते श्रोतुं। तर्हि छात्राः अधुना शृण्मः भवतां फलाफलम्। अहं तत् फलाफलम् उद्घोषणं कर्तुम् अहम् अस्माकं पर्यवेक्षिकां श्रीमत्याः निहारिका गन्तायतं महोदयाम् आहूयामि। सा अत्र फलाफल उद्घोषणं करिष्यन्ति, पुनः छात्राणां कृते मार्गदर्शनं करिष्यन्ति, पुनः किञ्चित् संस्कृतार्थम्। Good afternoon, Dilip sir. Thank you for inviting me to announce the name of the winners of the different competitions that we have conducted all throughout the week. Respected principal sir, respected coordinator ma'am, dear supervisors, and my dear colleagues, and my dear loving children. It was really a week of celebration, so to say, because every morning our ears got a treat to hear the sweet language of Sanskrit, the enthusiastic participants coming up with thoughts of the day, the news, followed by some beautiful speeches by our esteemed teachers. Definitely it was a treat to the ears. I should say it was a learning lesson for us, an inspiration as to how we can explore more in the language, how we can take the language forward, how we can make it reach to the people, those who do not know or those who know little like me. I really personally enjoyed the week, and I could see most of our children, those who are already well versed in Sanskrit, have taken part in many competitions with lot of interest, and it is a pleasure for me to declare their names. But before I do that, dear children, just a message. No doubt, DAV Chandrasekharpur platform has given you the opportunity to explore your talent, to display your talent, whatsoever you have done in these competitions of Shloka Abruti, debate, quiz, and others. But today I just want to suggest you, just don't wait for the opportunity to come to you. You need to create an opportunity, because you have got the support of your parents, support of the school, support of teachers to take you forward. In this generation, children are really lucky enough to get all this support to display their talent, to explore their talent. So dear children, you have to create an opportunity. Whatever this platform has already given you, try to come up with new suggestions from your side, because you are in a digital literacy generation. You are the digital literacy generation. So you are more tuned to technology. You are more connected to technology, well versed in technology. Through technology, how well you can take this language forward, we just wait for it. And I'm very happy right now to announce the names of those children who have really made this language even more interesting by their simple participation in the school activities. So to start with, Shloka Abruti, I'll call out the names. I think the e-certificates will reach the children. Dilip sir, e-certificates will reach the children. This is just for the announcement. The first position holder of Shloka Abruti competition is Soham Mahanti of Standard 8. I think he is very much present in this meeting. Can we focus on him, sir? Soham was very much there. Soham, if you are there, put on your camera, switch on your camera. Okay. The second position holder is Priyanshika Sahu of Standard 10.
Priyanshika, if you are there, you can switch on your video as well. I'm afraid they are not there. Karika Tanvi of Standard 9 and Samarpita Panda of Standard 6. Both of them bagged the 3rd position in Shloka Abruti competition. Congratulations, children. Just wait for the e-certificates to reach you. Similarly, a debate competition was also held and the 1st position holder is Priyanshika Sahu of Standard 10. G. Parinika of Standard 10 is the 2nd position holder, and the 3rd position goes to Manshita Naik and Ayushi Behra of Standard 9. Similarly, for the quiz competition, the 1st position holder is Abhishek Mahapatra of Standard 10. 2nd position is Amlan Jyoti Panda of Standard 10. And 3rd position holder is Swetapadma Samal of Standard 9. So congratulations, winners. Congratulations to all the participants. What you could do, perhaps many couldn't. So many congratulations to all the participants and special mention to the winners. The competition does not end here. The journey has started. And dear children, as I said, you need to create an opportunity with your new ideas, innovative ideas, so that we can take forward this language. And to wrap up, I would say language is the key to the prison. Today, when Sanjay sir was talking about Hanuman, the anecdote of Hanuman and Sita, I just could derive to one sentence, to one conclusion, that language, our own mother language, which is our own identity, which is our own culture, our heritage, can be the key to the prison. So thank you, Sanjay sir, for giving this food for thought. Thank you so much. Thank you, Dilip sir. धन्यवाद. भाषा अभिव्यक्ते माध्यम वर्तते, तदर्थम भाषा तो वर्तते. प्रथमतः भाषा यद्यपि सुधा वर्तते तरी अस्माकं सर्वं कार्यमपि शुद्धं भविष्यति. धन्यवाद. पुनः एकवारं कर्तव्यं वितनोमि अहम्. अधुना समयः आगतः. उत्कल भाषाम् एक प्रवादम् अस्ति, सरी सरी आसे जीवन प्रदीप, लिभि लिभि आसे बती. सरी सरी आसे जीवन प्रदीप, लिभि लिभि आसे बती. भाषा साहित्यर एका गंताघर से ही तो संस्कृत कीर्ति. धन्यवाद. अधुना वयम् आगच्छति अत्र धन्यवाद प्रदानस्य समयः. तर्हि कः कं धन्यवादं कारयति? अहं चिन्तितवान् कोऽपि एकः आगत्य यद्यपि धन्यवादं करिष्यति उत्तमं भविष्यति, परन्तु संस्कृत विभागतः धन्यवादं कारणीयं, कारण सर्वे बहु सुंदर रूपेण अत्र सहयोगं कृतवन्तः. प्रथमतः अहं कार्तज्ञं वितनोमि अस्माकं गुरुपादः, अध्यक्षपादः, अस्माकं उद्गातारः, प्रधान उद्गातारः श्रीमन्तः डॉक्टर केशवचंद्र सत्पति महोदयम्. एक श्लोकं तेषां कृते अस्ति, विद्या विभूषित कर्तव्यनिष्ठ अध्यक्षपाद अत्र समन्वित धन्यामहेवां तस्योपस्थितेन ऋणः अनुगृह्णातु मम धन्यवादः. तदनन्तरं पुनः पर्यायक्रमे आगच्छामि अस्माकं संयोजिका महोदयं प्रति, या सर्वदा अपि मार्गदर्शनं कृतवती, एवं करोतु एवं करोतु एवं करोतु इति. यदा कदाचित् अहं गतवान्, अस्तु भवान् करोतु, भविष्यति, सम्यक् भविष्यति, एवं प्रकार मनसि सर्वदा उत्साहं जागरयति. अतः तासां कृते अपि अहं संस्कृत विभागतः अहम् अपि कार्तज्ञं वितनोमि. तदनन्तरं पुनः
अस्माकं पर्यवेक्षिका तत्र अंजुश्री प्रधान महोदयाः तासां कृते अपि मम कार्तज्ञम् अहं वितोनमि। तदनन्तरम् अस्माकं पुनः एका पर्यवेक्षिका वर्तते निहारिका गन्तायत, सापि सदैव उत्साहं कारयति, अतः तासां कृते कार्तज्ञम् अपि वितोनमि। पुनः अस्माकम् अत्र विद्यते निहारकान्ति जेना महोदयः, तेषां कृते यदा अहं गतवान् सः अपि उत्साहं जागरयिष्यति, अतः तेषां कृते अपि धन्यवादं समर्पयामि। पुनः अस्माकं प्रमोद शिक्षक महोदय सः अपि सदैव अग्रे चलतु, सः अपि अत्र अपि तत्र भाषणं कृतवान्, अतः तेषां कृते अपि अहं धन्यवादं वितोनमि। तथैव अत्र सङ्गणक मध्ये ये साहाय्यं कृतवन्तः सर्वे गुरुचरणानां कृते अपि मम साधुवादं धन्यवादं विज्ञाय, तथैव अत्र उपस्थिताः छात्राणां कृते मम साधुवादं वितोनमि इति उक्त्वा विरमामि। जयतु भारतं, जयतु संस्कृतम्। ओ यं वैदिका मन्त्रदृश पुराणा इंद्रं यममातरिश्वानमाहु वेदान्तिर्नुनि वचनीयमेकं सत्श्रीयकालेति च शिखसन्त शास्ते चिकेचित् कतिचित् कुमारा स्वामीति पीतेति मातेति भक्त्या यं पार्थयन्ते जगदीशितारं यं ब्रह्म शब्देन विनिर्दिशन्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मां कश्चित् दुःखभाग् भवेत्। जय।